ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्ति। अथ पुरुषो हा वै नारायणो कामयत प्रजा सृजेयति नारायणात् प्राणो जायते मन सर्वेन्द्रियाणि च खं वायुर्ज्योतिरापः पृथिवी विश्वस्य धारिणी नारायणात् ब्रह्मा जायते नारायणात् रुद्रो जायते नारायणादिन्द्रो जायते नारायणात् प्रजापतिः प्रजायते नारायणात् द्वादशा विद्या रुद्रावसवः सर्वाणि च छन्दांसि नारायणादेव समुत्पद्यन्ते नारायणे प्रवर्तन्ते नारायणे प्रलीयन्ते। ॐ अथ नित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः शक्रश्च नारायणः द्यावा पृथिव्यौ च नारायणः कालश्च नारायणः विश्वश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अन्तरिश्च नारायणः नारायण एवेदं सर्वम् यदद्भुतं यच्च भव्यम् निष्कलो निरञ्जनो निर्विकल्पो निराख्यातः शुद्धो देव एको नारायणः न द्वितीयोऽस्ति कश्चित् य एवं वेद स विष्णुरेव भवति स विष्णुरेव भवति। ॐ इत्यग्रे व्याहरेत् नम इति पश्चात् नारायणायेति परिष्टात् ॐ इत्येकाक्षरं नम इति द्वे अक्षरे नारायणायति पञ्चाक्षराणि ये द्वै नारायणस्याष्टाक्षरं पदं यो हा वै नारायणस्याष्टाक्षरं पदमध्येति अनपप्रवः सर्वमायुरेति विन्दते प्राजापत्यगरायस्पोषं गौपत्यं ततोऽमृतत्वमश्नुते इति य एवं वेद प्रत्यगानन्दं ब्रह्म पुरुषं प्रणवस्वरूपम् अकार उकार मकार इति तानेकदा समभरत्यदेततोमिति यमुक्त्वा मुच्यते योगी जन्म संसार बंधना। ॐ नमो नारायणायति मंत्रोपासकः वैकुण्ठभुवन लोकं गमिष्यति तदिदं परं पुण्डरीकं विज्ञानघनं तस्मात् तदिदावन्मात्रम् ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनो सर्वभूतस्थमेकं नारायणं कारणरूपमकार परब्रह्मो एतदथर्वशिरोयोधीते प्रातर्धियानो रात्रिकृतं पापं नाशति सायवद्धियानो दिवसकृतं पापं नाशति। माध्यं दिनमादित्याभिमुखो धियान् पञ्चपातकोपपातकात् प्रमुच्यते सर्ववेदपारायण पुण्यं लभते नारायण सायुज्यमवाप्नोति नारायण सायुज्यमवाप्नोति। ॐ अथ पुरुषो हा वै नारायणो कामयत प्रजा सृजेयति नारायणात् प्राणो जायते मन सर्वेन्द्रियाणि च खं वायुर्ज्योतिरापः पृथिवी विश्वस्य धारिणी नारायणात् ब्रह्मा जायते नारायणात् रुद्रो जायते नारायणादिन्द्रो जायते नारायणात्
प्रजापतयः प्रजायन्ते नारायणात् द्वादशाविद्या रुद्रावसमः सर्वाणि च छन्दांसि नारायणादेव समुत्पद्यन्ते नारायणे प्रवर्तन्ते नारायणे प्रलीयन्ते ॐ अथ नित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः शक्रश्च नारायणः द्यावा पृथिव्यौ च नारायणः कालश्च नारायणः दिशश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अन्तरिश्च नारायणः नारायण एवेदं सर्वं यदद्भुतं यच्च भव्यम् निष्कलो निरञ्जनो निर्विकल्पो निराख्यातः शुद्धो देव एको नारायणः न द्वितीयोऽस्ति कश्चित् य एवं वेद स विष्णुरेव भवति स विष्णुरेव भवति ॐ इत्यग्रेव्या हवेत् नमः इति पश्चात् नारायणायेति परिष्टात् ॐ नित्यकाक्षरं नमः इति द्वे अक्षरे नारायणायति पञ्चाक्षराणि ये द्वे नारायणस्याष्टाक्षरं पदं यो हा वै नारायणस्याष्टाक्षरं पदमध्येति अल्पप्रवः सर्वमायुरेति विन्दते प्राजापत्यगरायस्पोषं गौपत्यं ततोऽमृतत्वमश्नुते ततोऽमृतत्वमश्नुते इति य एवं वेद प्रत्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् अकार उकारमकार इति तानेकदा समभरत्यदेतदोमिति यमुक्त्वा मुच्यते योगी जन्म संसार बन्धना ॐ नमो नारायणायति मन्त्रोपासकः वैकुण्ठभुवनलोकं गमिष्यति तदिदं परं पुण्डरीकं विज्ञानघनं तस्मात् तदिदावन्मात्रम् ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनो सर्वभूतस्थमेकं नारायणं कारणरूपमकार परब्रह्मो एतदथर्वशिरोर्योऽधीते प्रातर्धियानो रात्रिकृतं पापं नाशति सायवद्धियानो दिवसकृतं पापं नाशति माध्यं दिनमादित्याभिमुखो धियान् पञ्चपातकोपपातकात् प्रमुच्यते सर्ववेदपारायण पुण्यं लभते नारायण सायुज्यमवाप्नोति नारायण सायुज्यमवाप्नोति ॐ अथ पुरुषो हा वै नारायणो कामयत प्रजा सृजेयति नारायणात् प्राणो जायते मन सर्वेन्द्रियाणि च खं वायुर्ज्योतिरापः पृथिवी विश्वस्य धारिणी नारायणात् ब्रह्मा जायते नारायणात् रुद्रो जायते नारायणादिन्द्रो जायते नारायणात् प्रजापतयः प्रजायते नारायणात् द्वादशाविद्या रुद्रावसमः सर्वाणि च छन्दांसि नारायणादेव समुत्पद्यन्ते नारायणे प्रवर्तन्ते नारायणे प्रलीयन्ते ॐ अथ नित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः शक्रश्च नारायणः द्यावा पृथिव्यौ च नारायणः कालश्च नारायणः दिशश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अन्तरिश्च नारायणः नारायण एवेदं सर्वं यदद्भुतं यच्च भव्यम् निष्कलो निरञ्जनो निर्विकल्पो निराख्यातः शुद्धो देव एको नारायणः न द्वितीयोऽस्ति कश्चित् य एवं वेद स
स विष्णुरेव भवति स विष्णुरेव भवति ॐ इत्यग्रेव्या हरेत् नम इति पश्चात् नारायणायेति परिष्टात् ॐ इत्येकाक्षरं नम इति द्वे अक्षरे नारायणायति पञ्चाक्षराणि ये द्वै नारायणस्याष्टाक्षरं पदं यो हा वै नारायणस्याष्टाक्षरं पदमध्येति अनपप्रवः सर्वमायुरेति विन्दते प्राजापत्यगरायस्पोषं गौपत्यं ततोऽमृतत्वमश्नुते ततोऽमृतत्वमश्नुते इति य एवं वेद प्रत्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् अकार उकार मकार इति तानेकदा समभरत्यदेततोमिति यमुक्त्वा मुच्यते योगी जन्म संसार बंधना ॐ नमो नारायणायति मंत्रोपासकः वैकुंठभुवन लोकं गमिष्यति तदिदं परं पुण्डरीकं विज्ञानघनं तस्मात् तदिदावन्मात्रम् ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनो सर्वभूतस्थमेकं नारायणं कारणरूपमकार परब्रह्मो एतदथर्वशिरोर्योऽधीते प्रातर्धियानो रात्रिकृतं पापं नाशति सायवद्धियानो दिवसकृतं पापं नाशति माघ्यं दिनमादित्याभिमुखो धियान् पञ्चपातकोपपातकात् प्रमुच्यते सर्ववेदपारायण पुण्यं लभते नारायण सायुज्यमवाप्नोति नारायण सायुज्यमवाप्नोति य एवं वेद इत्युपनिषत् ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति।